नमस्काराः। इदानीं तात्पर्यज्ञानस्य विषये किञ्चित् विचार्यते। तात्पर्यज्ञानमपि शाब्दबोधे कारणम् इति नैयायिकानाम् आशयः। तात्पर्यज्ञानस्य कारणत्वं नास्ति इति नागेशभट्टः। तत्र किं नाम तात्पर्यम् इति नैयायिकमतरीत्या किञ्चित् विस्तरेण उक्त्वा अन्येषां मते तात्पर्यज्ञानस्य किं स्थानम् इति पश्यामः। न्यायकुसुमाञ्जलिग्रन्थे न्यायाचार्याः उदयनाचार्याः उद्देश एव तात्पर्यम् इति श्लोके तात्पर्यं नाम उद्देशः वेदे तावत् इच्छारूपं तत् तात्पर्यं कस्यचित् पुरुषस्य संभवति स च पुरुषः अस्मदादिः न भवति इति कृत्वा तदाश्रयत्वेन ईश्वरः सिद्ध्यति इत्युक्तवान् इति प्रतिपादितवन्तः। तात्पर्यं नाम व्युत्पादितमपि तैः तदेव परं यस्य तत् तत्परं तस्य भावः तात्पर्यम् इति परशब्दस्य साध्यं प्रतिपाद्यं प्रयोजनम् उद्देश्यम् इति चत्वारः अर्थाः भवितुम् अर्हन्ति। एकैकोऽपि अर्थः इदानीं विचार्यते। परशब्दस्य साध्यम् इत्यर्थो वा प्रतिपाद्यम् इत्यर्थो वा प्रयोजनम् इत्यर्थो वा उद्देश्यम् इति अर्थो वा। तत्र साध्यम् इति अर्थः यदि स्वीक्रियते तर्हि तत्परत्वं नाम तत्साध्यकत्वम् इति लभ्यते। प्रमेयं हि साध्यम् इति वक्तव्यं न हि प्रमाणस्य शब्दस्य प्रमेयं जन्यं। प्रमेयं हि ज्ञाप्यमेव। अतः वेदे कर्माणि प्रतिपाद्यन्ते, कर्मसु प्रवृत्तिः प्रतिपाद्यते, तथा निवृत्तिरपि ततः प्रतिपाद्यते। एतेषाम् अर्थवादरूप वेदवाक्यजन्यत्वं नास्ति इति कृत्वा तत्प्रतिपाद्यकत्वरूप तत्साध्यकत्वरूप तात्पर्यम् अर्थवादानां न संभवति। इति दोषः। तत्साध्यकत्वम् इति पक्षः मास्तु, तत्प्रतिपाद्यकत्वम् इति पक्षः भवतु इति चेत् तदानीमपि अयमेव दोषः। वायुर्वै क्षेपिष्ठा देवता इत्याद्याः ये अर्थवादाः तेषां कर्मबोधकत्वं नास्ति। प्रतिपाद्यत्वं नाम प्रतीति विषयत्वं, तत्प्रतिपाद्यकत्वं नाम तज्जन्य तत्प्रतिपाद्यकत्वं नाम शब्दाधीन प्रतिपत्ति विषय तत्कत्वम् इति भवति।
वायुर्वै क्षेपिष्ठा देवता इत्यादीनाम् अर्थवादवाक्यानां कर्मबोधकत्वं नास्ति। अतः इमानि वाक्यानि कर्मबोधकानि न भवन्तीति कर्म तात्पर्यवन्ति इति वक्तुं न शक्यते इति दोषः। तत्प्रयोजनकत्वं तात्पर्यम् इति तृतीयः पक्षः। तत् प्रयोजनं यस्य तत् तत्प्रयोजनकम्, तत्प्रयोजनकत्वं तात्पर्यम् इति तृतीयपक्षे प्रश्नः क्रियते, यः पुरुषः श्रोता तस्य प्रयोजनम् इति विवक्षितं वा, यः वक्ता तस्य प्रयोजनम् अत्र विवक्षितं वा इति विचारः। तत् प्रयोजनं यस्य इत्यत्र श्रोतुः प्रयोजनं न विवक्षितं। श्रोतुः प्रयोजनाभावेपि वाक्यस्य क्वचिद् अर्थे तात्पर्यं प्रामाण्यञ्च लोके दृश्यते। न हि सर्वस्यापि वाक्यस्य तत्तच्छ्रोत्र अभिमत प्रयोजनपरत्वं कल्पयितुं शक्यते। तथा कल्प्यते चेत् आप्तः अनाप्तः इति विभागः एव न भवति। तत्तच्छ्रोत्रभिमत प्रयोजन परत्वं यदि सर्वेषां वाक्यानां भवति तदा सर्वाणि वाक्यानि तत्तच्छ्रोत्रभिमत प्रयोजनपराण्येव इति कृत्वा कस्यापि वाक्यस्य अनाप्त उच्चरितत्वं न स्यात्। अतः चतुर्थः पक्षः स्वीकार्यः। तदुद्देश्यकत्वं तात्पर्यम् इति। यदुद्देशेन यः शब्दः प्रवृत्तः सः शब्दः तत्परः। उद्देशो नाम इच्छा। तथा च तद्विषयक इच्छाधीनत्वं तत्परत्वम् इति स्वीक्रियते। लोके प्रशंसापरं वाक्यं भवति, निन्दापरञ्च वाक्यं भवति। उपादान इच्छया प्रशंसापरं वाक्यं प्रयुज्यते। तस्य वस्तुनः हानेच्छया निन्दापरं वाक्यं प्रयुज्यते। अत्र प्रश्नः गंगायां घोषः इत्यत्र तीर तात्पर्यं स्वीक्रियते। तीर तात्पर्यं नाम तीरेच्छा अधीनत्वम् इति वक्तव्यम्। तीरस्य विषये इच्छा नास्ति किल वक्तुः इति चेत् तीरविषयक ज्ञानेच्छा तत्र स्वीकर्तव्या। एवञ्च उदयनाचार्याणाम् आशयः यद्विषयक ज्ञानेच्छया यः शब्दः प्रयुक्तः सः तच्छब्दार्थः इति। अत्र चिन्तामणिकाराः गंगेशोपाध्यायाः एवं वदन्ति, वस्तुतस्तु इतर पदस्य इतर पदार्थ संसर्ग ज्ञान परत्वं तात्पर्यं तच्च वेदे न्यायाद् अवधार्यते। लोके न्यायात् प्रकरणादेर्वा अतएव शाब्दबोधे न अनियत हेतुकत्वम् इति।
अनेन ग्रंथेन इतरपदस्य इतरपदार्थसंसर्गज्ञानपरत्वं तात्पर्यमिति कथनेन तात्पर्यस्वरूपमुक्तम्। तात्पर्यज्ञानं शाब्दज्ञानजनकम् इत्यपि उक्तम्। अत्र तत्साध्यकत्वं तत्परत्वम् इति वक्तुं न शक्यते इति उदयनाचार्यैः उक्तरीत्या मणिकारैरपि उक्तं वर्तते। तत्प्रतिपाद्यकत्वं तत्परत्वम् इति पक्षे मणिकारैः अन्योन्याश्रयः उक्तः। कथमिति चेत् तन्निष्ठा स्वजन्यप्रतीतिविषयता तादृशप्रतीतिविषयताकत्वं तत्परत्वम् इति वक्तव्यम्। स्वजन्या यदि प्रतीतिर्भवति तदानीं स्वजन्य प्रतीतिघटितस्य तात्पर्यस्य ज्ञानं भवति। तात्पर्यज्ञाने सति स्वस्मात् प्रतीतिर्भवति इति अन्योन्याश्रयः अत्र उक्तः वर्तते। तत्प्रयोजनकत्वं तात्पर्यम् इति पक्षः उक्तः। अयं पक्षः यद्यपि उदयनाचार्यैः खण्डितः तथापि तत्प्रयोजनकत्वं तत्परत्वम् इति पक्षः एतैः समर्थितः। तच्छब्दार्थः प्रतीतिः प्रवृत्तिनिवृत्ति च इत्यपि उक्तम्। प्रयोजनत्वञ्च न साध्यत्वं। प्रयोजनत्वं यदि साध्यत्वं भवति तदानीं पूर्वोक्तदोषः भवति। अतः प्रतिपादक इच्छा विषयत्वं प्रयोजनत्वम् इत्युक्तम्। प्रतिपादको नाम वक्ता, तथा च वक्ता यदर्थ विषयक प्रतीति प्रवृत्ति निवृत्तिच्छया यं शब्दं प्रयुङ्क्ते सः शब्दः तत्परः इति मणिकारैः निरुक्तं वर्तते। प्रयोजनशब्देन प्रतीतिः प्रवृत्तिः निवृत्तिश्च विवक्षिता इति पूर्वमेव उक्तम्। परन्तु चिन्तामणिकाराः वयं तु ब्रूमः इत्यारभ्य अन्यं पक्षं नूतनतया प्रतिपादयति। अयम् आशयः। नानार्थ शब्दः हर्यादि शब्दः तत्र क्रमेण अनेक पदार्थाः बोध्यन्ते। गंगायां घोषमत्स्यौ स्तः इत्यत्र गंगापदात् आवृत्य प्रवाहः ततः तीरञ्च क्रमेण बोध्येते इत्युक्तम्। यतः सकृदुच्चरितः शब्दः सकृदेव अर्थं गमयति इति न्यायः जागर्ति। इदं मतं तत्प्रयोजनकत्वं तात्पर्यम् इति रीत्या उपपादितं तत्त्वचिन्तामणिकारैः। परन्तु मणिकाराः आवृत्त्या क्रमेण अनेकार्थबोधकत्वम् इति न स्वीकुर्वन्ति। तत्त्वचिन्तामणिकार मते सकृदुच्चरितशब्दः सकृदेव अर्थं गमयति इति न्यायः एव नास्ति। यदि अयं न्यायः स्वीक्रियते तर्हि तात्पर्यज्ञानस्य कारणत्वमेव न सम्भवति। सैन्धवादिपदात् अनेकार्थस्य उपस्थितौ एव हि
तात्पर्यज्ञानं प्रवर्तते इति। तर्हि सैन्धवादिपदस्थले तात्पर्यसत्त्वे अनेकार्थविषयक बोधोपि भवति इति आशयः। नानार्थ पदोच्चारणस्य उभयपरतायां सत्यां न आवृत्तिकल्पनम् इति मणिकाराः। न च युगपद्वृत्तिद्वय विरोधः भवति इति प्रष्टव्यम्। यत्र मुख्य लाक्षणिकयोः एकैकमात्रपरत्वग्रहः तत्र वृत्तिद्वय ज्ञानस्य शाब्दबोध जनकत्वाभावः। अनेकान्वयबोध परत्वग्रहे तु नास्ति वृत्तिद्वय ज्ञानस्य परस्पर शाब्दधी प्रतिबंधकत्वम्, अपितु भवत्येव मुख्य लक्ष्य उभय विषयकः शाब्दबोधः। एवंच मणिकारमते नानार्थादिस्थले आवृत्त्या क्रमेण अनेकार्थबोधकत्वम् इति न स्वीकृतम् इति। तात्पर्यज्ञानस्य कारणत्ववादिनः ते। केचित्तु यस्य संशय व्यतिरेक निश्चयो यत्प्रतिबंधकौ तन्निश्चयस्तद्धेतुः इति नियमवशेन तात्पर्यनिश्चयस्य शाब्दबोधं प्रति कारणत्वम् आहुः। अयं विषयः मुक्तावली व्याख्यानादिषु दृश्यते। तात्पर्यस्य निश्चयः, तात्पर्यस्य संशयः, तात्पर्याभाव निश्चयश्च शाब्दबोध प्रतिबंधकः। तर्हि तात्पर्य निश्चयः शाब्दबोधं प्रति कारणम् इति फलति इति आशयः। केचन नानार्थकस्थले तात्पर्य निश्चयः कारणं भवतु, शाब्दबोध सामान्यं प्रति शाब्दज्ञान सामान्यं प्रति तात्पर्यज्ञानस्य कारणत्वे प्रमाणं नास्ति इति प्रश्नं विधाय तात्पर्यज्ञानस्य शाब्दबोध सामान्यं प्रति कारणत्वं वदन्ति। कथमिति चेत् नानार्थशक्त सैन्धवादि पदजन्य लवणादि शाब्दबोधत्वावच्छिन्नं प्रति तात्पर्यज्ञानं कारणम् इति कल्पनापेक्षया सैन्धवादि पदजन्य लवणादि शाब्दबोधत्वावच्छिन्नं प्रति तात्पर्यज्ञानं कारणम् इत्युक्तौ लाघवं भवति। नानार्थशक्त इति अंशः कार्यकारणभावे न प्रवेश्यताम्। तथा च लक्षणया शक्तिभ्रमेण वा घटादिपदजन्य लवणादि शाब्दबोधेपि तात्पर्यज्ञानस्य कारणत्वं पर्यवस्यते। नानार्थस्थले युगपदेव अर्थद्वयबोधः इति मणिकाराणाम् आशयः। सकृदुच्चरितशब्दः सकृदेव अर्थं गमयति इति न्यायः तैः न स्वीकृतः। प्राचीनास्तु उभयत्र तात्पर्यसत्त्वे
क्रमेणैव अर्थद्वयबोधः इति वदन्ति। नवीनानाम् आशयः कस्य अर्थस्य प्रथमं बोधः कस्य अर्थस्य द्वितीयबोधः इति विनिगमकाभावेन आवृत्तिस्वीकारः न युक्तः। युगपदेव अर्थद्वयविषयकः एको बोधः इति वदन्ति ते। तत्र तात्पर्यं पदस्य वा अर्थस्य वा इति विचारः भवति। कारिकावल्यां वक्तुरिच्छा तु तात्पर्यम् इति वर्तते। तत्र दिनकरीये घटमानय इत्यादौ कर्मत्वविशेष्यक आधेयता संसर्गक घटप्रकारक प्रतीति इच्छा वक्तुस्तात्पर्यम् तादृश इच्छया उच्चरितम् इदं वाक्यम् इत्याकारकं श्रोतुः तात्पर्य ज्ञानं शाब्दबोधे कारणम् इति उक्तमस्ति। तत्र वाक्ये एव तात्पर्यम् अस्ति इति गम्यते। तर्कसंग्रह दीपिकायां तत्प्रतीति इच्छया उच्चरितत्वं तात्पर्यम् इत्युक्तम्। तत्र नीलकंठ प्रकाशिकायां तीरादिरूप अर्थ प्रतीत्यर्थः इत्युक्तम्। तेन पदार्थ प्रतीतिः अपि तत्प्रतीति इच्छया इत्यत्र प्रतीति पदेन ग्रहीतुं शक्यते इति आगतम्। तत्र प्रभाव्याख्याने पदविशेष्यकम् इति शब्दप्रयोगः कृतः। पदविशेष्यकं श्रोतृनिष्ठं ज्ञानम् इति। एवञ्च इदं तात्पर्यं पदनिष्ठं भवितुमर्हति वाक्यनिष्ठं च भवितुमर्हति। उभयत्रापि दार्शनिकानाम् अभिमतिः अस्ति इति ज्ञायते। नागेश भट्टास्तु तात्पर्यज्ञानस्य कारणत्वं न स्वीकुर्वन्ति। तेषाम् अयम् आशयः घटकर्मक आनयनं बोधनीयम् इति इच्छया घटम् आनय इति प्रयुक्तम्। तदानीं घटकर्मक आनयनं बोध्यते। इदं स्वरसम्। यः पुरुषः घटकर्मक आनयन बोधेच्छया उच्चरितमिति न जानाति, तादृश उच्चरितत्व अभावं जानाति, नाम तथा नोच्चरितमिति जानाति, अन्यविध बोधेच्छया उच्चरितम् इति वा जानाति, तदानीं घटकर्मक आनयन बोधस्तु न जायते। तदानीं अन्यविध बोधेच्छया उच्चरितत्व ज्ञानं घटकर्मक आनयन बोधेच्छया उच्चरितत्वाभाव ज्ञानञ्च प्रतिबंधकम् इति न कल्पनीयम्। घटकर्मक आनयन बोधस्तु न जायते। कुतः इति चेत् एतादृश ज्ञानद्वयं प्रतिबंधकम् इति कल्पनीयम्। तत्र घटकर्मक आनयन विषयक बोधं प्रति इदं घटमानय इति वाक्यं घटकर्मक आनयन प्रतीतीच्छया वक्त्रा उच्चरितम्
इत्याकारक तात्पर्य ग्रहः कारणमिति वक्तव्यम् इति अत्र नैयायिकः वदेत्। नानार्थक पदस्थले पदविषयकः अपि तात्पर्यग्रहः शाब्दबोध कारणम् इति स्वीकर्तव्यम्। अतएव प्रकरणादि ज्ञानाभावे इदं पदम् एतदर्थकं वा अन्यार्थकं वा इति संदेहो भवति। उच्चरितत्व घटित तात्पर्यस्य ज्ञान अपेक्षितं। मौनि श्लोकादि स्थलेपि सूक्ष्मम् उच्चारणं ज्ञायते एव इति। एतादृश नैयायिक पक्षं नागेशभट्टाः खण्डयन्ति। शुकादिवाक्यस्थले देवता प्रसादेन पूर्वजन्म संस्कारेण वा प्रयोगः भवति। वक्तृ व्यतिरेक निश्चयोपि वर्तते। शुकस्य तात्पर्यं नास्ति इति निश्चये सत्यपि बोधः जायते। अतः तात्पर्य ज्ञानं शाब्दबोध कारणम् इति न वक्तव्यम्। शुकः तात्पर्याभाववान् इति तु सर्वैः निश्चितमेव। तथापि शाब्दबोधः तत्र भवति। एवमेव देवता प्रसादेन पूर्वजन्म संस्कारेण वा मूर्खेण बालेन च उत्तम काव्यं रचितं चेदपि तस्य मूर्खस्य बालस्य वा तात्पर्यं नास्ति इति निश्चये सत्यपि शाब्दबोधः भवति। अतः तात्पर्यज्ञानं न कारणम् इति तेषाम् आशयः। तात्पर्यज्ञानं कारणं चेत् अस्मात् पदात् वाक्याद्वा अर्थद्वय विषयकः बोधः जायते। तात्पर्यं तु क्व इति न जानीमः इति अनुभव विरोधः। शाब्दबोधः जायते इति अनुभूयैव सः वदति तात्पर्यं कुत्र इति न जानामि इति। तेन तात्पर्य ज्ञाने असत्यपि शाब्दबोधः भवति इति स्वीकर्तव्यम् इति आयाति। अत्र नागेशभट्टाः संख्या संज्ञा सूत्रे भाष्यं प्रमाणयन्ति। इहार्थम उत्तरार्थम च उद्देश्य कोटौ संख्याग्रहणं कर्तव्यम्। इतरथा हि असंप्रत्ययः अकृत्रिमत्वात् यथा लोके इति उक्त्वा आद्यफलार्थं न कर्तव्यम् इति आह भगवान् भाष्यकारः। तत्र प्रदीप व्याख्यानम् उद्योत व्याख्यानञ्च बहुधा अस्माभिः परिशीलनीयम्। अत्र कश्चित् प्रश्नः तात्पर्यज्ञानं शाब्दबोधं प्रति यदि न कारणं गेहे सैन्धवम् अस्ति इति वाक्यात् गेहे लवणमस्ति न वा इति सन्देह अनुपत्तिः।
उभय विषयक बोधस्य ततः जननात् लवण बोधात्मक निश्चय रूप प्रतिबंधक सत्वात् तात्पर्य ज्ञानस्य हेतुत्वे तु अश्वे तात्पर्य ज्ञानेन अश्वबोधस्यैव उत्पत्त्या लवण अबोधेन तत्संशय उपपत्तिः इति प्रश्नः। तत्र समाधत्ते नागेशभट्टः तात्पर्य ज्ञानेन अश्वविषयक ज्ञाने प्रामाण्य निश्चये सति तदितर लवण विषयक ज्ञाने अप्रामाण्य बुद्धिः जायते। एवंच गेहे लवणम् अस्ति वा न वा इति संदेहः संभवति। निश्चयः संशयं प्रति प्रतिबन्धकः, तथापि अप्रामाण्य ज्ञानाभाव विशिष्टः एव निश्चयः संशय प्रतिबन्धकः। अत्र हि अप्रामाण्य ज्ञानम् अस्ति इति संशयः न प्रतिबध्यते इति यावत्। अत्र पुनः प्रश्नः नैयायिकानां तत्परत्वाभावज्ञाने सति तदन्यपरत्वज्ञाने सति च तदर्थविषयकबोधः न अनुभूयते। अतः फलबलात् तयोः ज्ञानयोः प्रतिबन्धकत्वं स्वीकर्तव्यम्। तदपेक्षया तत्परत्व ज्ञानस्य कारणत्वम् उच्यताम्। तत्परत्वाभाव ज्ञानाभावस्य तदन्यपरत्व ज्ञानाभावस्य शाब्दबोध कारणत्व कल्पनापेक्षया तत्परत्व ज्ञानं कारणम् इति स्वीक्रियताम् इति चेत् तयोर्ज्ञानयोः तत्तदर्थ विषयक बोधे प्रतिबंधकत्वं नास्ति, अप्रामाण्य ग्रह जनकत्वमेव वर्तते। बोधं प्रति प्रतिबंधकता नास्ति इति। वेदांत परिभाषायाम् अद्वैतिनः तत्प्रतीति इच्छया उच्चरितत्वं तात्पर्यम् इति पक्षं न स्वीकुर्वन्ति। अर्थज्ञानशून्येन पुरुषेण उच्चरितात् वेदात् अर्थ अज्ञान प्रसंगात् इति। अतः तत्प्रतीति इच्छया उच्चरितत्वं न तात्पर्यम् अर्थज्ञान शून्येन पुरुषेण उच्चरिताद् वेदात् अर्थज्ञानं हि संभवति एव लोके। अतः तत्प्रतीति जनन योग्यत्वं तात्पर्यम् इति वक्तव्यम्। गेहे घटः इति वाक्यं गेहे घट संसर्ग प्रतीति जनन योग्यम्। न तु पट संसर्ग जनन योग्य पट संसर्ग प्रतीति जनन योग्यम् इति। अत्र प्रश्नः सैन्धवम् आनय इत्यत्र लवणानयन प्रतीति इच्छया वाक्योच्चारणं यत्र जातं तत्र अश्व संसर्ग प्रतीति जनने योग्यता वर्तते इति कृत्वा लवणपरत्व ज्ञान दशायामपि अश्वस्य प्रतीति स्यात् इति प्रश्नः। समाधानम् उच्यते तदितर प्रतीति इच्छया अनुच्चरितत्वे सति
तत्प्रतीति जनन योग्यत्वम् इति वक्तव्यम्। तत्र हि तदितर प्रतीतिच्छया अनुच्चरितत्वं नास्ति इति कृत्वा अश्वबोधः न भवति। शुकादिवाक्ये अव्युत्पन्न उच्चरित वेदवाक्य स्थले च तत्प्रतीति जनन योग्यत्वम् अस्ति वाक्ये, तथैव तदितर प्रतीति इच्छायाः एव अभावात् तदन्य प्रतीति इच्छया अनुच्चरितत्वं संभवति। तत्र अर्थद्वय प्रतीति इच्छया यत्र उच्चरितं तत्र कथं समन्वयः क्रियते इति चेत् तदन्यमात्र प्रतीति इच्छया अनुच्चरितत्वं तत्र विवक्षितम्। तत्प्रतीति इच्छया अनुच्चरितत्वे सति तदन्य प्रतीति इच्छया उच्चरितत्वं यत् तदभावः। पुनः वदामि, तदन्य मात्र प्रतीति इच्छया अनुच्चरितत्वे सति तत्प्रतीति जनन योग्यत्वं तात्पर्यम्। अर्थद्वय प्रतीति इच्छया यत्र उच्चरितं तत्र तु समन्वयः भवति। तत्प्रतीति इच्छया अनुच्चरितत्वे सति तदन्य प्रतीति इच्छया उच्चरितत्वस्य अभावः। तदन्य मात्र प्रतीति इच्छया अनुच्चरितत्वम् इत्यस्य अर्थः। तत्प्रतीति इच्छया अनुच्चरितत्व विशिष्ट तदन्य प्रतीति इच्छया उच्चरितत्वस्य अभावः विवक्षितः। यत्र अर्थद्वय प्रतीति इच्छया उच्चरितत्वं तत्र तदन्य प्रतीति इच्छया उच्चरितत्वं यद्यपि अस्ति, परन्तु तत्प्रतीति इच्छया अनुच्चरितत्वं नास्ति इति कृत्वा विशेषणाभावात् विशिष्टाभावः संभवति इति समन्वयः। तत्र वेदांत परिभाषायाः परिशीलनेन वाक्यनिष्ठा तत्परतैव ज्ञायते। अत्र तात्पर्यं नाम काचन वृत्तिः वर्तते इति आलंकारिकाः वदन्ति। काव्यप्रकाशे स्याद्वाचकः लाक्षणिकः शब्दः अत्र व्यञ्जकः त्रिधा वाच्यादयस्तदर्थाः स्युः तात्पर्यार्थोऽपि केषुचित् इति तात्पर्यस्यापि वृत्तित्वम् उक्तम्। एवं अर्वाचीन ग्रंथे प्रतापरुद्रीयादौ अपि तात्पर्यस्य वृत्तित्वं क्वचित् उक्तम्। काव्यप्रकाशे तु तात्पर्यार्थः विशेष वपुः अपदार्थोऽपि वाक्यार्थः समुल्लसति इति अभीतान्वयवादिनां मतम् इति उक्तं वर्तते। तेन पदवृत्ति विषयाणामेव अर्थानां परस्पर संबंधः यदा जिज्ञासितः तदानीं तात्पर्याख्य वृत्त्या वाच्यार्थ विलक्षणः संसर्गात्मकः वाक्यार्थः भासते इति लभ्यते। पदानां तावत् पदार्थे वृत्तिः वर्तते, वाक्यार्थे तावत्
तात्पर्याख्या वृत्तिः अस्ति इति अनेन लभ्यते। एवञ्च मम्मटानाम् आशयः यत् तात्पर्याख्या वृत्तिः अभिहितान्वयवादिनां मते स्वीकृता इति। परन्तु तात्पर्याख्या वृत्तिः कुमारिलभट्टपादैः उक्ता वा इति चेत् तत्र उच्यते न विमुञ्चन्ति सामर्थ्यं वाक्यार्थेऽपि पदानिनः तन्मात्रावसितेषु येषु पदार्थेभ्यः स गम्यते वाक्यार्थमितये तेषां प्रवृत्तौ नान्तरीयकं पाके ज्वालेव काष्ठानां पदार्थप्रतिपादनम् इति भट्टपादाः वदन्ति। तत्र पदैः अभिहिताः पदार्थाः वाक्यार्थं प्रतिपादयन्ति इति स्पष्टमेव उक्तं। तत्र वाक्यार्थमितेः शाब्दत्वं कुतः इति चेत् पदार्थ बोध्यत्वादेव वाक्यार्थस्य। वाक्यार्थो लक्ष्यमाणो हि सर्वत्रैवेति न स्थितिः इति भट्टानाम् उक्तिः। न्यायरत्नमालायां पार्थसारथि मिश्रैः तस्मान्न वाक्यं न पदानि साक्षात् वाक्यार्थबुद्धिं जनयन्ति किन्तु पदस्वरूपाभिहितैः पदार्थैः संलक्ष्यते साविति सिद्धमेतत् इत्युक्तम्। तत्र मीमांसकानां तात्पर्याख्या वृत्तिः न सम्मता इत्येव भाति। न्यायमञ्जर्यां जयन्तभट्टाः तात्पर्यशक्तिं प्रतिपादयन्ति। इयञ्च पंक्तिः तत्र वर्तते न अभिधात्री शक्तिः अन्वित विषय्या किन्तु अन्वय व्यतिरेकानुगत निष्कृष्ट स्वार्थ विषयैव तात्पर्य शक्तिस्तु तेषाम् अन्वितावगम पर्यन्ता सह व्यापारात् व्यापारस्य एतदीयस्य निराकांक्ष प्रत्यय उत्पादन पर्यन्तत्वात् इति पंक्तिः दृश्यते। इयं पंक्तिः जयन्तभट्टानां तात्पर्याख्य शक्तिः अंगीकृता इति अवगमयति। परंतु प्राथम्याद् अभिधातृत्वात् तात्पर्योपगमादपि इति प्रकरणपञ्चिका श्लोकं व्याकुर्वाणाः जयन्तभट्टाः अन्यत्र च तात्पर्याख्यां वृत्तिं न बोधयन्ति। अतः तात्पर्याख्या वृत्तिः तेषां न अभिमता इति अस्माभिः विचार्य ज्ञातव्यम्। खण्डदेवाचार्यः तात्पर्याख्य वृत्तिं प्रतिपादयति।
इति केचन मन्यन्ते। कुतः इति चेत् आकृत्यधिकरणे न चैवं विभक्त्यर्थस्य अभिधेयार्थ अन्वयित्व व्युत्पत्तिभङ्गः गंगायां घोष इत्यादौ लक्ष्येप्यर्थे अधिकरणत्वादि अन्वयदर्शनेन तादृश विभक्तेरेव व्युत्पत्तेरेव असिद्धेः। अतः वृत्त्या प्रकृत्युपस्थापित अर्थान्वयित्वमेव विभक्त्यर्थस्य क्वचित् आद्यबोधे क्वचित् पार्ष्ठिकबोधे व्युत्पत्ति सिद्धम् इत्यादिकम् उक्त्वा अग्रे तदपि अस्मिन् पक्षे तात्पर्याख्य वृत्ति विषयत्वेन शाब्दत्वस्य लक्ष्येपि स्थापयिष्यमाणत्वात् अकिंचित्करम् इत्युक्तम्। एवमेव न्यायसुधायां भट्ट सोमेश्वरेण गम्यमानस्यापि तात्पर्यवृत्त्या शाब्दत्वात् इत्युक्तम्। एवमेव श्लोकवार्तिक व्याख्याने आचार्याः पार्थसारथि मिश्राः पदार्थ अवसित अभिधा व्यापाराणामपि पदानां तत्र अनवसित तात्पर्याणां वाक्यार्थ अवगतावेव तात्पर्यमिति कथयन्तः तात्पर्याख्य वृत्तिं स्वीकुर्वन्ति इति भाति। परन्तु तात्पर्याख्या वृत्ति मीमांसकानां न अभिमता। व्याकरणाधिकरणे मीमांसा कौस्तुभे तात्पर्यस्य वृत्तित्व निराकरणपूर्वकम् आकांक्षाभास्यत्वं संसर्गस्य प्रतिपादयामास आचार्यः खण्डदेवः। अतश्च पदानामेव पदार्थेषु शक्तिकल्पनात् वाक्यार्थस्य च समभिव्याहारादेव लक्षणया भान उपपत्तेः न तत्र वाक्यस्य शक्तिर्युक्ता इति तत्रत्य पंक्तिः। तर्हि पूर्वोक्त ग्रन्थानां का गतिः इति चेत् तेषां तात्पर्यस्य वृत्तित्व बोधने न तात्पर्यम्। तात्पर्य विषयत्वं शाब्दत्व प्रयोजकम्। अत्र अयं निष्कर्षः कर्तव्यः। वार्तिक न्यायसुधा न्यायरत्नाकरयोः परिशीलने पदनिष्ठा तात्पर्याख्या वृत्तिः स्वीकृता इति भाति। पदार्थ अभिधान शक्ति अतिरिक्ता तात्पर्याख्या वृत्तिः यदि वाक्यार्थबोध अनुगुणा यदि स्वीक्रियते तदा प्राभाकरमतापेक्षया वैलक्षण्यं किमपि न स्यात्। आनुभावक शक्ति स्थाने तात्पर्यवृत्तिः स्वीकृता इति भवति। अतएव खण्डदेवाचार्याः वाक्यार्थस्य लाक्षणिकत्वं प्राचीन मीमांसकोत्वम् अस्वीकृत्य तात्पर्य वृत्ति गम्यत्वञ्च अस्वीकृत्य समभिव्याहार अपरपर्याय पद आनुपूर्वी गम्यत्वमेव वाक्यार्थस्य इति विवृण्वन्ति। वस्तुतः
तेषामपि न्यायसुधाकाराणां वार्तिककाराणां पार्थसारथिमिश्राणां च तात्पर्याख्य वृत्त्यंतर स्वीकारे निर्भरः नास्ति इत्येव अस्माभिः वक्तव्यम्। ते तावत् वाक्यार्थ बोधस्य लक्षणया जन्यत्वं स्वीकुर्वन्ति। एवञ्च पदार्थोपस्थिति द्वारा शाब्दबोध उपायभूतः पदनिष्ठो व्यापारः वृत्तिः, तात्पर्यं तु साक्षात् शाब्दबोध प्रयोजको व्यापारः न वृत्तिः इति गदाधर भट्टाचार्याः अपि शक्तिवादे प्रतिपादयन्ति। इति तात्पर्यस्य पृथक् वृत्तित्वं नास्ति इत्येव युक्तम्। अतएव मणिकाराः तात्पर्याधीना हि वृत्तिः न वृत्त्यधीनं तात्पर्यम् इति असकृत् वदन्ति। अस्य अयम् अर्थः। तात्पर्य निर्वाहिका वृत्तिः सा च इह न गौणी न वा लक्षणेति शक्तिः सिद्ध्यति तेषाम् आशयः। तात्पर्य निर्वाहाय वृत्तिः स्वीक्रियते, तात्पर्यमेव वृत्तिः न भवति इति आशयः। एवञ्च नैयायिकमतरीत्या नानार्थकादिस्थले तात्पर्यज्ञानस्य कारणत्वं स्वीकर्तव्यम्, अन्यत्र मास्तु इति एकः पक्षः। अथवा सर्वत्रापि तात्पर्यज्ञानस्य शाब्दबोधसामान्यं प्रति कारणत्वम् इति अपरः पक्षः। इदञ्च तात्पर्यं पदनिष्ठं वा भवतु अर्थनिष्ठं वा भवतु तात्पर्यस्य पृथक् वृत्तित्वं तु न स्वीक्रियते इति नैयायिकमतं सामान्यतः अस्माभिः उपपादितम्। एतावत्पर्यन्तं तात्पर्यज्ञानस्य शाब्दबोधकारणत्वविषये अस्माभिः विचारः कृतः कश्चन। नमो नमः।